मलं शरीरस्य च वैद्यकेन योपाकरोत्तं प्रवरं मुनीनां पतञ्जलिं प्राञ्जलिरानतोऽस्मि। तत्कर्म यन्न बन्धाय साविद्याय विमुक्तये आयासाय परं कर्म विद्यान्या शिल्पनैपुणम्। अनुवर्तय। श्रीगुरुभ्यो नमः। अवगतं खलु पूर्वतनम्? आम् आचार्य। किं चिन्तनं कृतमासीत् अस्माभिः इति चेत् आचार्यप्रवृत्तिः तत्र ज्ञापिका भवति। दीर्घे ह्रस्वाश्रितं कार्यं न भवति इत्यत्र इति चिन्तनं क्रियमाणमासीत्। तत्र छे च इति सूत्रानन्तरं दीर्घा च इति सूत्रं पठ्यते। तत् सूत्रं ज्ञापकं भवति इति चिन्तनं कृतं। तत् अग्रे पुनः विचारः कृतः दीर्घा च इति सूत्रं ज्ञापकं भवितुं नार्हति, यतः तत्तु पदान्ताद्वा इत्यत्र अनुवृत्त्यर्थम् अपेक्षितम्। यदि तत्र अनुवृत्तिः न स्यात् तर्हि कुर्यच्छाया इत्यादावपि विकल्पः स्यात्, तच्च न इष्टम्। अतः किं क्रियते? दीर्घः च इति सूत्रं पठ्यते। अतः तद् न व्यर्थं, तर्हि व्यर्थं सत् दीर्घे ह्रस्वाश्रितं कार्यं न भवति इत्यत्र ज्ञापकमपि भवितुं नार्हति इति विचारः एतावत् कृतः आसीत्। एतावत् स्पष्टम् इति भावयामि। अधुना अग्रे किं चिन्तनं क्रियते इति चेत् पङ्क्तिं पठन्ति वा केऽपि? यत्र हि योगविभागं नैतदस्ति ज्ञापकं करोति ततः वा आचार्य? तत् समाप्तं। तद् ज्ञापकं भवितुं नार्हति। यत्तर्हि वा? हा एवं, यत्तर्हि योगविभागं करोति। पदान्तात् वा इति चेत् आमां तर्हि आक्षेपबाधकभाष्यम् आं तथा पठामि। आम् एवं यत्तर्हि योगविभागं करोति इतरथा अस्ति वा? इतरथा हि दीर्घात् पदान्तात् वा इत्येव ब्रूयात् आक्षेपभाष्यम् इह तर्हि आम्। पश्यन्तु, इदानीं किं वदन्ति? तद्दिने अग्रजेन प्रश्नः एकः पृष्टः आसीत्, एकमेव सूत्रं कर्तुं शक्यते खलु इति। तदेव इदानीम् उच्यमानमस्ति। यदि अनुवृत्त्यर्थं दीर्घात् इति सूत्रं यद् उच्यमानं तद् यदि पदान्ताद्वा इत्यत्र अनुवृत्त्यर्थं पठ्यमानम् इति यदि भवद्भिः उच्यते, केवलम् अनुवृत्त्यर्थं तावदेव स्यात्, तर्हि किं कर्तव्यमासीत्? एकमेव सूत्रं कर्तव्यमासीत्। दीर्घात् पदान्ताद्वा इति एकमेव सूत्रं पठितुं शक्यते स्म। केवलं दीर्घात् इति सूत्रं यत् पठ्यमानं तत् पदान्ताद्वा इत्यत्र अनुवृत्त्यर्थं तावदेव तस्य प्रयोजनं। तर्हि किं कर्तव्यमासीत्? एकमेव सूत्रं कर्तव्यमासीत्। योगविभागः न कर्तव्यः आसीत्। योगविभागः अर्थात् पृथक् पृथक् पाठः न कर्तव्यः आसीत्। सम्यक् वा? परन्तु तत्तु न कृतं। दीर्घात् इति आदौ पठितं, ततः पदान्ताद्वा इति सूत्रं पठितमिति कृत्वा पृथक् सूत्रकरणात् ज्ञाप्यते अत्र दीर्घे ह्रस्वाश्रितं कार्यं न भवति इति। सम्यक् वा? आचार्य। तद्दिने पृष्टस्य प्रश्नस्य उत्तरं लब्धं वा? आम् आम् भगिनि लब्धं, परन्तु इतोपि तत्र तर्हि अत्र तु किं ज्ञापकत्वमेव सिद्धं? सत्यम्। अन्ततो गत्वा ज्ञापकत्वं सिद्धम्। इदानीं सिद्धम्। अस्तु, अग्रे पठन्ति वा तर्हि इदानीं? आमाचार्य। आक्षेपभाष्यम् इह तर्हि खट्वाभिः मालाभिः अतोभिस् ऐस् इति ऐस् भावः प्राप्नोति। अस्तु, तर्हि इदानीम् अत्र दोषः नास्ति, अपरं दोषं दर्शयन्ति। तुक् प्राप्नोति इति आरब्धमासीत्, तत्र इदानीं दोषः कथञ्चित् वारितः। अतः किं कुर्वन्ति इदानीम् इति चेत् अन्यत्र दोषं दर्शयन्ति। कुत्र इति चेत् खट्वाभिः मालाभिः इति रूपमस्ति।
खट्वा इति शब्दात् भिस् प्रत्यये अत्र इदानीं खट्वा भिस् इति स्थिते खट्वा इत्यत्र यः आकारः तत्र आकारे अकारोऽपि वर्तते सम्यक् वा तर्हि आकारे विद्यमानः यः अकारः तम् अकारं निमित्तीकृत्य अतो भिस् ऐस् इत्यनेन सूत्रेण किं स्यात् अतः परस्य भिसः ऐस् आदेशः प्राप्नोति खट्वाभिः मालाभिः इत्यत्र इति दोषः यदि वर्णैकदेशाः गृह्यन्ते वर्णग्रहणेन तर्हि खट्वाभिः मालाभिः इत्यत्रापि अकारं निमित्त आकारे अकारोऽपि वर्तते तर्हि आकारेण अकारस्यापि ग्रहणं भवति इत्यतः किं स्यात् अतो भिस् ऐस् इत्यनेन सूत्रेण भिसः स्थाने ऐस् आदेशः स्यात् इति दोषः ऐस् आदेशः प्राप्नोति खलु अत्र इति दोषः सम्यक् आम् आचार्य इह तर्हि खट्वाभिः मालाभिः अतो भिस् ऐस् इति ऐस् भावः प्राप्नोति इति आक्षेपः क्रियते अस्य समाधानम् इतः परम् अग्रे पठ्यते पठन्ति वा आक्षेपबाधक भाष्यं तपरकरण सामर्थ्यात् न भविष्यति किं वदन्ति इदानीं भवद्भिः उच्यमानं खट्वाभिः मालाभिः इत्यत्र आकारे अकारोऽपि वर्तते तर्हि आकारेण अकारस्य ग्रहणं भवति इत्यतः तस्मात् परे विद्यमानस्य भिसः ऐसादेशः प्राप्नोति इति खलु परन्तु न प्राप्नोति किमर्थम् इति चेत् अतः इति तपरकरणं तत्र सूत्रे कृतं वर्तते तर्हि तपरकरणात् किं ज्ञायते यत्र अकारः केवलः वर्तते तत्र तावदेव किं भवति भिसः अतः तत् तादृश अकारात् परे विद्यमानस्य एव भिसः किं भवति ऐस् आदेशः भवति अत्र तु इदानीं किमस्ति आकारः वर्तते आकारस्थः अकारः अस्ति अतः अत्र किं न प्राप्नोति ऐस् आदेशः न प्राप्नोति इति समाधानं दीयते तपरकरणं कृतम् अतः इति तपरकरणात् ज्ञायते अत्र किं नास्ति यत्र प्रधानः ह्रस्वः एव अकारः वर्तते तत्र केवलं किं भवति तादृश अकारात् परे विद्यमानस्य तावदेव ऐस् आदेशः प्राप्नोति अत्र तु इदानीं किं नास्ति प्रधानः ह्रस्वः आकारः नास्ति अपि तु आकारस्थः आकारः वर्तते सम्यक् वा अतः अत्र किं भवति ऐस् आदेशः न प्राप्नोति तस्मात् खट्वाभिः मालाभिः इति इष्टमेव रूपं सिद्ध्यति अतः वर्णैकदेशाः यद्यपि गृह्यन्ते तथापि दोषस्तु नास्ति इति दोषः वायते स्पष्टम् इत्युक्ते अत्र वर्ण एकादेश इति स्वीकृत्य अत्र दोषः नास्ति इति उक्तमस्ति आम् आचार्य आमाम् अस्तु तर्हि आकार इत्युक्ते वर्णैकदेशाः गृह्यन्ते चेत् अत्र दोषः इति आदौ खट्वाभिः मालाभिः इति दोषः दर्शितः आकारेण अकारोऽपि गृह्यते इत्यतः इदानीं किम् उच्यमानं यद्यपि वर्णैकदेशाः गृह्यन्ते तथापि अत्र तु दोषः नास्ति किमर्थम् इत्युक्ते तत्र अतोभिसैस् इत्यत्र तपरकरणं कृतमस्ति तपरकरणात् किं ज्ञाप्यते यत्र प्रधानः अकारः केवलः वर्तते तत्र तावदेव कार्यं भवति तादृश अकारात् परे विद्यमानस्यैव ऐस् आदेशः भवति अत्र खट्वाभिः इत्यत्र खट्वा इति आकारः वर्तते न तु प्रधानः स्वतन्त्रः अकारः ह्रस्वः आकारः नास्ति आकारे अकारः वर्तते आम् अतः अत्र न भवति तर्हि यद्यपि वर्णैकदेशाः गृह्यन्ते तथापि दोषः नास्ति इति उक्तमे तावत् स्पष्टम् आमाम् आम् आचार्य अपरकरणसामर्थ्यात् न भविष्यति इति समाधानम् अस्तु तर्हि अन्यत्र दोषं दर्शयन्ति अग्रे पठामि आचार्य आक्षेपभाष्यम् इह तर्हि याता वाता अतो लोपः धातुके इति अकार लोपः प्राप्नोति क्षम्यतां लोपः आर्धधातुके
इति अकारलोपः प्राप्नोति। अस्तु, तर्हि इदानीं किम् इत्युक्ते इतोपि एकं दोषं दर्शयन्ति। वर्णैकदेशाः यदि वर्णग्रहणेन गृह्यन्ते तर्हि अन्यत्र दोषः भवति। कुत्र? याता वाता। कथं याता इति रूपं सिद्ध्यति इति वक्तुं शक्यते वा? तृच् प्रत्ययान्तरूपम् अस्ति इति मन्ये। एवं, यातृ इति या अस्ति। प्रापणे, सत्यं, या या प्रापणे इति प्रापणे धातोः नुल् तृचौ इत्यनेन सूत्रेण तृच् प्रत्यये अनगादेशे दीर्घे याता इति भवति रूपम्। अस्तु, पश्यन्तु, अत्र इदानीं या इति आकारे अकारोऽपि वर्तते अवयवः। तर्हि वर्णग्रहणेन अर्थात् आकारग्रहणेन अकारस्यापि ग्रहणं भवति। तर्हि अधुना अत्र किं स्यात् इति चेत् यः आकारे विद्यमानः अकारः तस्य अकारस्य अतो लोपः इत्यनेन सूत्रेण आर्धधातुके उपदेशे यदकारान्तम् अङ्गम् तस्य किं भवति? अकारस्य लोपः भवति इति उच्यते अतो लोपः इत्यनेन सूत्रेण। अवगतम्? अतो लोपः इत्यनेन सूत्रेण यः अकारः वर्तते आकारे याता इत्यत्र, या प्रापणे इति धातोः यः आकारे विद्यमानः अकारः तस्य अकारस्य लोपः स्यात् अतो लोपः इत्यनेन सूत्रेण यदि वर्णैकदेशाः वर्णग्रहणेन गृह्यन्ते इति उच्यते। तर्हि तृच् प्रत्ययः आर्धधातुकः वर्तते। तर्हि आर्धधातुके प्रत्यये परे यदकारान्तमङ्गम् तस्य अकारस्य लोपः इति उक्तत्वात् तत्र स्यात्। सम्यक् वा? आम् आचार्य। इह तर्हि याता वाता अतो लोपः आर्धधातुके इति अकारलोपः प्राप्नोति इति आक्षेपः। अस्तु, अतः अग्रे तद् आक्षेपस्य समाधानम् अग्रे पठ्यते। अग्रे पठन्ति वा? आक्षेपबाधकभाष्यम् ननु च अत्रापि तपरकरणसामर्थ्यात् एव न भविष्यति। समानम् इदानीं समाधानं यत्पूर्वमुक्तं। तपरकरणात् यत्र ह्रस्वः अकारः भवति तत्र केवलं तत् कार्यं भवति इति यथा अतोभिस् ऐस् इत्यत्र उक्तं तथैव अत्रापि अतो लोपः इत्यत्रापि अतः इति तपरकरणमस्ति। तर्हि तपरकरणादेव अत्रापि किं वदामः? यत्र स्वतन्त्रः ह्रस्वः अकारः वर्तते तत्र तावदेव अकारस्य लोपः भवति इति उच्यते अनेन सूत्रेण। अतः अत्रापि दोषः नास्ति इति वदामः इति समाधानं वदन्ति। सम्यक् वा? ननु च अत्रापि तपरकरणसामर्थ्यादेव न भविष्यति। किं न भविष्यति? लोपः न भविष्यति। याता इत्यत्र आकारस्थस्य अकारस्य लोपः न भविष्यति। यतः यत्र स्वतन्त्रः आकारः तत्र केवलं लोपः तु भवति। अत्र किमस्ति? अतः इति तपरकरणम् अस्ति इति कृत्वा इति वदामः समाधानम्। सम्यक् वा? वक्तुं शक्यते खलु? अत्र अतः इति षष्ठ्यन्तेन निर्दिष्टं किल? न, तपरकरणम् आदेशरूपेण न उक्तं किल? यदि आदेशरूपेण उक्तं तर्हि लोपः खलु विधीयते। पश्यन्तु, इदानीम् आक्षेपः तैः क्रियमाणः अस्ति। मया सिद्धान्तपक्षः न उच्यमानः। इदानीम् आक्षेपः मया क्रियमाणः अस्ति। तर्हि अतः इति तत्र किमस्ति? तपरकरणं तैः स्वीक्रियमाणमस्ति, न तु षष्ठ्यन्तम्। वस्तुतः षष्ठ्यन्तम्, यतः तत् अकारस्य एव खलु स्थाने लोपः विधीयते। सत्यम्, अतः तत्र तपरकरणं नास्ति इति सिद्धान्तितः पक्षः। परन्तु ते किं कुर्वन्ति इत्युक्ते षष्ठ्यन्तं न स्वीकुर्वन्ति,
तपरकरणम् अस्ति इति चिन्तयित्वा एवं वदन्ति तत्र। तर्हि तेषां चिन्तनमेव एव भ्रमात्मकम्। एवमेव। अतः इदानीम् अग्रे वदन्ति, पश्यन्तु, तपरकरणस्य इदं प्रयोजनं न इति वदन्ति। वस्तुतः तेषाम् अत्र अस्माभिः षष्ठ्यन्तम् इदम् इति अस्वीकृत्यापि दोषः वारयितुं शक्यते। षष्ठ्यन्तम् इति उक्त्वा एव दोषः वारणीयः इति नास्ति। कथमिति इदानीं वदन्ति अग्रे, दोषं वारयन्ति। यद्यपि अत्र तपरकरणं, तथापि भवद्भिः इदानीं यत् समाधानं दीयमानं, तपरकरणात् यत्र प्रधानः अकारः तत्र केवलम् अतो लोपः इति सूत्रं प्रवर्तते इति यद्भवद्भिः उच्यमानं तद् न इति साधयन्ति। यतः अत्र तपरकरणस्य अन्यदेव प्रयोजनमस्ति इति वदन्ति ते। किम् इति अग्रे पङ्क्तिं पठन्ति वा इदानीम्? अग्रे उच्यते, आक्षेपसाधकभाष्यम् अस्ति हि किमस्ति, अन्य अस्ति वा, किमस्ति, अभि अस्ति वा अत्र अस्ति आचार्य? हि अन्यत् तपरकरणे आम्, प्रयोजनम्। अस्ति हि अन्यत् तपरकरणे प्रयोजनं। किं सर्वस्य लोपः मा भूत् इति। पश्यन्तु, इदानीं तपरकरणसामर्थ्यादेव अत्र न भवति इति वदामः इति भवन्तः यदि वदन्ति तर्हि तद् वक्तुं न शक्यते। यतः अत्र तपरकरणस्य अन्यदेव किञ्चित् प्रयोजनं वर्तते। किम् इति चेत् अकारेण, पश्यन्तु, अकारेण आकारस्यापि ग्रहणं भवति, सत्यं खलु? अकारः आकारमपि गृह्णाति, तर्हि अकारेण आकारस्यापि ग्रहणं भवति इत्यतः तत्र आकारे एकस्य एव अकारस्य लोपः भवतु। अकारेण आकारोऽपि गृह्यते, तर्हि आकारे अकारद्वयमस्ति, तर्हि तत्र आकारे एकस्य एव अकारस्य लोपः भवतु, सम्पूर्णस्य अकारस्य लोपः मा भूत् इति एतदर्थं किं क्रियमाणं, तपरकरणं क्रियमाणं वर्तते। अतः तपरकरणसामर्थ्यात् तत्र अकारस्य लोपः न भवति इति वक्तुं न शक्यते इति समाधानम् इदानीं दीयमानं तैः। सम्यक् वा? आमां, तर्हि अत्र तपरकरणस्य प्रयोजनम् उक्तमस्ति इदानीं, सर्वस्य लोपः मा भूत् प्रयोजनमुक्तं। अतः तद् ज्ञापकं हा। भवितुं न अर्हति। अस्तु, आकारस्थस्य अकारस्य लोपः न भवति इत्यत्र ज्ञापकं तु भवितुं नार्हति, यतः तस्य प्रयोजनमस्ति। सति प्रयोजने तद् न व्यर्थं, यदि व्यर्थं न तर्हि न ज्ञापकमपि इति उक्तमिदानीम्। सम्यक्? अस्ति हि अन्यत् तपरकरणे प्रयोजनं। किं? सर्वस्य लोपो मा भूदिति। आकारस्य सम्पूर्णस्य लोपः मा भूत्, एकस्य एव अकारस्य लोपः भवतु इति धिया किं कृतमस्ति, तपरकरणं कृतं वर्तते इति समाधानं पठ्यते। एवम् उक्ते सति अग्रे पुनः वदन्ति, पठन्ति वा? प्रयोजनबाधकभाष्यम् अथ क्रियमाणे तपरे परस्य लोपे कृते पूर्वस्य कस्मात् न भवति? सत्यं खलु? पश्यन्तु, इदानीं याता इत्यत्र आकारः वर्तते, अस्तु वा? तत्र आकारे अतो लोपः इत्यनेन सूत्रेण आकारद्वयमस्ति। द्वयोर्मध्ये यः परः अकारः वर्तते तस्य अकारस्य लोपः क्रियते आदौ। आकारे अकारद्वयमस्ति, तर्हि तत्र यः परः अकारः तस्य लोपः क्रियते। तस्य इदानीं लोपे, परस्य लोपे कृते इतोपि यः एकः पूर्वः आकारः प्राप्नोति तस्यापि लोपः भवितुमर्हति खलु अनन्तरं, कुतः न भवति? ज्ञातं वा? अर्थात् आचार्य अत्र अकार अकार मिलित्वा आकार अस्ति, तेन अत्र अकारद्वयम् इति मन्तव्यं वा? सत्यं सत्यम्। ओ एवम्, अवगतम्। पश्यन्तु, इदानीं तैः किम् उक्तम् इत्युक्ते एतावत्पर्यन्तं तैः किं प्रतिपादितं?
अकारेण आकारस्यापि ग्रहणं भवति, तत्र आकारे एकस्य एव अकारस्य लोपः भवतु, द्वयोः अपि लोपः मा भूत् इति एतदर्थं तपरग्रहणं कृतम् इति तैः साधितम् एतावता। अतः एतैः किम् उच्यते पुनः इत्युक्ते आकारे अकारद्वयमस्ति, तर्हि द्वयोर्मध्ये एकस्य अकारस्य आदौ लोपं कृत्वा तदनन्तरम् एकः अकारः यः शिष्यते तस्यापि लोपः भवितुमर्हति खलु, कस्मात् तस्य लोपः न भवति, स्यात् खलु इति आक्षेपः। आम् आचार्य। स्पष्टम्? आम्। अथ क्रियमाणे तपरे परस्य लोपे कृते पूर्वस्य कस्मात् न भवति? अकारद्वयमस्ति, द्वयोर्मध्ये आदौ किं क्रियते? परस्य लोपः क्रियते। परस्य लोपे कृते यः शिष्टः पूर्वः तस्यापि तदनन्तरं लोपः कर्तुं शक्यते खलु, किमर्थं न भवति इति आक्षेपः। अतः समाधानम् अग्रे पठ्यते। पङ्क्तिं पठन्ति वा? प्रयोजन साधक भाष्यम परलोपस्य स्थानिवत् भावात् असिद्धत्वात् च प्रदीपः पठन् प्रदीपः अस्तु पठन्तु पठन्तु। आम् प्रदीपः असिद्धत्वात् च इति असिद्धत्वात्राभात् इत्यनेन असिद्धवद् अत्र अभात्, क्षम्यताम्, असिद्धवदत्राभात्। आम् असिद्धवत् अत्राभात्। इदानीम् अत्र तर्हि सूत्रमस्ति। समाधानं किं दीयते इत्युक्ते परस्य लोपे कृते पूर्वस्य लोपः कस्मात् न भवति इति चेत् आकारे अकारद्वयं यदस्ति तत्र परस्य यस्य लोपः कृतः तस्य अचः परस्मिन् पूर्वविधौ इत्यनेन सूत्रेण स्थानिवद्भावः भवति। पूर्वस्य अकारस्य लोपे कर्तव्ये यः परः अकारः लुप्तः सः स्थानिवद्भावं प्राप्नोति। सम्यक्? परनिमित्तः अजादेशः, परनिमित्तः अर्थात् तत्र इदानीं याता इत्यत्र तृच् प्रत्ययं निमित्तीकृत्य अजादेशः जायमानः, लोपरूपः आदेशः, अतो लोपः इत्यनेन सूत्रेण। तर्हि तृच् प्रत्ययनिमित्तकः यः लोपरूपः अजादेशः सः किं स्थानिवद्भावं प्राप्नोति कदा? अकारस्य लोपे कर्तव्ये। सम्यक्? तर्हि पूर्वस्य अकारस्य लोपे कर्तव्ये परः अकारः स्थानिवद्भावं प्राप्नोति इति कृत्वा किं भवति? अतो लोपः इति सूत्रदृष्ट्या तु परः एव अकारः वर्तते तत्र, न तु पूर्वः। तस्मात् पूर्वस्य अकारस्य लोपः भवितुं नार्हति अत्र इति सिद्ध्यति। सम्यक्? आम् स्थानिवद्भावेन न भवति इति। न भवति, स्थानिवद्भावः भवति इत्यतः पूर्वस्य अकारस्य लोपः न भवति। आम्। असिद्धत्वं कथमत्र उच्यते इति चेत् असिद्धवदत्राभात् इत्यधिकारे पाठात् असिद्धत्वम् उच्यते। स्पष्टम्? अत्र असिद्धवद् अत्राभात् इति सूत्रसङ्ख्या अस्ति तत्र एव खलु आचार्य? 6 अध्याये प्रथमपादे कानिचन सूत्राणि। षष्ठाध्याये इदं सूत्रं षष्ठाध्याये चतुर्थपादे वर्तते, असिद्धवदत्राभात् इति। चतुर्थ वा? आमां चतुर्थे 22 एवं सूत्रमस्ति इदं। तर्हि तदग्रिमसूत्रादारभ्य आपादसमाप्तिपर्यन्तं, चतुर्थपादसमाप्तिपर्यन्तं यानि सूत्राणि पठितानि सन्ति तानि समानाश्रये कार्ये कर्तव्ये परस्परं तेषां किमुच्यते? असिद्धत्वम् उच्यते। आमाचार्य। तर्हि इदं सूत्रमपि तत्र पठितमस्ति, अतो लोपः इत्यपि। अतः किं क्रियते? तत्र तस्य असिद्धत्वम् उच्यते, परस्परम् असिद्धत्वात् पूर्वस्य अकारस्य लोपः भवितुम् अत्र नार्हति इति समाधानं दीयते। एतावत् स्पष्टम् इति भावयामि। अद्य एतावत् भवतु, अग्रिमं श्वः अनुवर्तयामि। अस्तु आचार्य।
अस्तु अधुना समापयामहे। योगेन चित्तस्य पदेन वाचाम् मलं शरीरस्य च वैद्यकेन योपाकरोत्तं प्रवरं मुनीनां पतञ्जलिं प्राञ्जलिरानतोऽस्मि। तत्कर्म यन्न बन्धाय साविद्याय विमुक्तये आयासाय परं कर्म विद्यान्या शिल्पनैपुणम्। सर्वेभ्यः धन्यवादाः। पुनर्मिलामः। धन्यवादः आचार्य, नमस्कारः आचार्य, नमस्ते। शुभदिनं, मिलामः।